विश्वकर्मा उवाच नमामि परमात्मनं सच्चिदानन्दविग्रहं चराचरगुरुं सर्वकारिणां सकारिणं गुणैश्च गुणातीतं सृष्टिस्थित्यन्तकारिणं सर्वव्यापिनं ईशानं व्यक्त अव्यक्तस्वरूपिणम् अगम्यं सर्वदेवानां मुनिहृत्वपद्मवासिनं सिद्धिबुद्धिपतिं नाना भक्तसिद्धिप्रदं विभुम् अभक्तकामदहनं सहस्रविसन्निभम् अनेकशक्तिसंयुक्तं दैत्यदानवमर्दनम् अनादिं व्ययं शान्तं जरामरणं वर्जितं प्रीतनुं च त्रयैमूलं ब्रह्मविष्णुशिवात्मम् नमामि परमात्मनं सच्चिदानन्दं विग्रहं चराचरं गुरु सर्वकारणानं च कारणं गणेशं च गुणातीतं सृष्टिसिद्ध्यन्तं कारिणं सर्वव्यापिनमाशनं व्यक्त अव्यक्तस्वरूपिणम् अगम्यं सर्वदेवानां मुनिहृत्पद्मवासिनं सिद्धिबुद्धिपतिं नाना भक्तसिद्धिप्रदं विभुम् अभक्तकामदहनं सहस्रविसिन्निभम् अनेकशक्तिसंयुक्तं दैत्यदानवमर्दनम् अनादिव्ययं शान्तं जरामरणं वर्जितं श्रीतनुं च त्रयीमूलं ब्रह्मविष्णुशिवात्मम् नमामि परमात्मनं सच्चिदानन्दविग्रहं चराचरं गुरु सर्वकारणां सकारणं गणेशं च गुणातीतं सृष्टिसिद्ध्यन्तं कारिणं सर्वव्यापिनीं शानं व्यक्त अव्यक्तस्वरूपिणम् अगम्यं सर्वदेवानां मुनिहृत्पद्मवासिनीं सिद्धिबुद्धिं पतिं नाना भक्तसिद्धिप्रदं विभुम् अभक्तकामदहनं सहस्रविसन्निभम् अनेकशक्तिसंयुक्तं दैत्यदानवमर्दनम् अनादिव्ययं शान्तं जरामरणं वर्जितं श्रीतनुं च त्रयीमूलं ब्रह्मविष्णुशिवात्मम् नमामि परमात्मनं सच्चिदानन्दविग्रहं चराचरं गुरुं सर्वकारणानां च कारणं गणेशं च गुणातीतं सृष्टिसिद्ध्यन्तं कारिणं सर्वव्यापिन्निशाननं अव्यक्तस्वरूपिणिम् अगम्यं सर्वदेवानां मुनिहृत्पद्मवासिनीं सिद्धिबुद्धिं पतिं नाना भक्तसिद्धिप्रदं विभुम् अभक्तकामदहनं सहस्रविसन्निभम् अनेकशक्तिसंयुक्तं दैत्यदानवमर्दनम् अनादिव्ययं शान्तं जरामरणं वर्जितं श्रीतनुं च त्रयीमूलं ब्रह्मविष्णुशिवात्मम् नमामि परमात्मनं सच्चिदानन्दविग्रहं चराचरं गुरुं सर्वकारणानां च कारणं गणेशं च गुणातीतं सृष्टिसिद्ध्यन्तं कारिणं सर्वव्यापिनीं जाननम् अव्यक्तव्यक्तस्वरूपिणीम् आगम्य सर्वदेवानां मुनिहृत्पद्मवासिनीं सिद्धिबुद्धिपतिं नाना भक्तसिद्धिप्रदं विभुम् अभक्तकामदाहनं सहस्रविसन्निभम् अनेकशक्तिसंयुक्तं दैत्यदानवमर्दनम् अनादिं व्ययं शान्तं जरामरणं वर्जितं श्रीतनुं च त्रयीमूलं ब्रह्मविष्णुशिवात्मम् नमामि परमात्मनं सच्चिदानन्दविग्रहं चराचरं गुरु सर्वकारणानां च कारणं गणेशं च गुणातीतं सृष्टिसिद्ध्यन्तं ततं कारिणं गणेशं सर्वव्यापिनं शानं अव्यक्तस्वरूपिणम् अगम्यं सर्वदेवानां मुनिहृतपद्मवासिनीं सिद्धिबुद्धिपतिं नाना भक्तसिद्धिप्रदं विभुम् अभक्तकामदहनं सहस्रविसन्निभम् अनेकशक्तिसंयुक्तं दैत्यदानवमर्दनम् अनादिं व्ययं शान्तं जरामरणवर्जितं श्रीतनुं च त्रयैमूलं
ब्रह्मविष्णुशिवात्मम् नमामि परमात्मनं सच्चिदानन्दविग्रहं चराचरं गुरुं सर्वकारणानां च कारणं गणेशं च गुणातीतं सृष्टिसिद्ध्यन्तं कारिणं सर्वव्यापिनीं शानं व्यक्तव्यक्तस्वरूपिणीम् अगम्य सर्वदेवानां मुनिहृत्पद्मवासिनीं सिद्धिबुद्धिपतिं नाना भक्तसिद्धिप्रदं विभुम् अभक्तकामदहनं सहस्रविसन्निभम् अनेकशक्तिसंयुक्तं दैत्यदानवमर्दनम् अनादिव्यं शान्तं जरामरणवर्जितं श्रीतनुं च तयैमूलं ब्रह्मविष्णुशिवात्मम् नमामि परमात्मनं सच्चिदानन्दं विग्रहं चराचरं गुरुसर्वकारणानां च कारणं गणेशं च गुणातीतं सृष्टिसिद्ध्यन्तं कारिणं सर्वव्यापिन्विनिशानं व्यक्त अव्यक्तस्वरूपिणीम् अगम्य सर्वदेवानां मुनिरतं पद्मवासिनीं सिद्धिबुद्धिपतिं नाना भक्तसिद्धिप्रदं विभुम् अभक्तकामदहनं सहस्रविसन्निभम् अनेकशक्तिसंयुक्तं दैत्यदानवमर्दनम् अनादिं व्ययं शान्तं जरामरणं वर्जितं श्रीतनुं च त्रयैर्मूलं ब्रह्मविष्णुशिवात्मम् नमामि परमात्मनं सच्चिदानन्दं विग्रहं चराचरं गुरुं सर्वकारणानां च कारणं गणेशं च गुणातीतं सृष्टिसिद्ध्यन्तं कारिणं सर्वव्यापिनीं शानं अव्यक्तस्वरूपिणीम् अगम्यं सर्वदेवानां मुनिरतं पद्मवासिनीं सिद्धिबुद्धिं पतिं नाना भक्तसिद्धिप्रदं विभुम् अभक्तकामदहनं सहस्रविसन्निभम् अनेकशक्तिसंयुक्तं दैत्यदानवमर्दनम् अनादिव्ययं शान्तं जरामरणवर्जितं श्रीतनुं च त्रयैर्मूलं ब्रह्मविष्णुशिवात्मम् नमामि परमात्मनं सच्चिदानन्दविग्रहं चराचरं गुरुं सर्वकारणानां च कारणं गणेशं च गुणातीतं सृष्टिसिद्ध्यन्तं कारिणं सर्वव्यापिनीमीशानं व्यक्त अव्यक्तस्वरूपिणीम् अगम्यं सर्वदेवानां मुनिहृत्पद्मवासिनीं सिद्धिबुद्धिपतिं नाना भक्तसिद्धिप्रदं विभुम् अभक्तकामदहनं सहस्रविसन्निभम् अनेकशक्तिसंयुक्तं दैत्यदानवमर्दनम् अनादिं व्ययं शान्तं जरामरणवर्जितं श्रीतनुं च त्रयैर्मूलं ब्रह्मविष्णुशिवात्मम् नमामि परमात्मनं सच्चिदानन्दविग्रहं चराचरं गुरुं सर्वकारणानां च कारणं गणेशं च गुणातीतं सृष्टिसिद्ध्यन्तं कारिणं सर्वव्यापिनीं शानं अव्यक्तस्वरूपिणीम् अगम्यं सर्वदेवानां मुनिहृत्पद्मवासिनीं सिद्धिबुद्धिपतिं नाना भक्तसिद्धिप्रदं विभुम् अभक्तकामदहनं सहस्रविसन्निभम् अनेकशक्तिसंयुक्तं दैत्यदानवमर्दनम् अनादिव्यं शान्तं जरामरणवर्जितं श्रीतनुं च त्रयैर्मूलं ब्रह्मविष्णुशिवात्मम् नमामि परमात्मनं सच्चिदानन्दं विग्रहं चराचरं गुरुं सर्वकारणानां च कारणं गणेशं च गुणातीतं सृष्टिसिद्ध्यन्तं कारिणं सर्वव्यापिनीं शानं व्यक्तव्यक्तस्वरूपिणीम् अगम्यं सर्वदेवानां मुनिहृत्पद्मवासिनीं सिद्धिबुद्धिं पतिं नाना भक्तसिद्धिप्रदं विभुम् अभक्तकामदहनं सहस्रविसन्निभम् अनेकशक्तिसंयुक्तं दैत्यदानवमर्दनम् अनादिं व्ययं शान्तं जरामरणवर्जितं श्रीतनुं च त्रयैर्मूलं ब्रह्मविष्णुशिवात्मम् नमामि परमात्मनं सच्चिदानन्दं विग्रहं चराचरं गुरुसर्वकारणानां
कारणानां च कारणं गणेशं च गुणातीतं सृष्टिसिद्ध्यन्तं कारणम् सर्वव्यापिनीं शानं व्यक्तव्यक्तस्वरूपिणीम् अगम्यं सर्वदेवानां मुनिहृतपद्मवासिनीं सिद्धिबुद्धिपतिं नाना भक्तसिद्धिप्रदं विभुम् अभक्तकामदहनं सहस्रविसन्निभम् अनेकशक्तिसंयुक्तं दैत्यदानवमर्दनम् अनादिव्यं शान्तं जरामरणवर्जितं श्रीतनुं च त्रयैमूलं ब्रह्मविष्णुशिवात्मम्